शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृतगीताश्रवणाय सर्वेषां स्वागतम्। वयमिदानीं चतुर्दशाध्यायं पठामः। चतुर्दशाध्याये त्रयोविंशतितमश्लोकपर्यन्तं पठितम्। त्रयोविंशतिश्लोकः अपि पठितः। श्लोकः कीदृशः इत्युक्ते उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते इति। तत्र विषयः कः, सन्दर्भः? गुणातीतेन भवितव्यम् इति श्रीकृष्णः उक्तवान्। किं गुणान् अतीत्य मनुष्यः जन्म मृत्यु जरा दुःखैः विमुक्तो भविष्यति इति तत्र 20तमश्लोके श्रीकृष्णः उक्तवान्। गुणान् एतान् अतीत्य त्रीन् गुणान् अतीत्य गत्वा अर्थात् गुणातीतो भूत्वा देही किं किं भवति, जन्म मृत्यु जरा दुःखैः विमुक्तो भवति इति उक्तवान्। तदानीम् अर्जुनस्य प्रश्नाः आसन्। त्रयः प्रश्नाः आसन्। कीदृशाः त्रयः प्रश्नाः, कीदृशाः के ते प्रश्नाः इत्युक्ते प्रथमं गुणातीतस्य लक्षणानि कानि इति। गुणातीतस्य चिह्नानि अथवा लक्षणानि कानि इति। कैर्लिङ्गैः त्रीन् गुणान् एतान् अतीत्य भवति प्रभो इति। अनन्तरं द्वितीयप्रश्नः किम् आचारः, तस्य आचारः लोकव्यवहारः कथं भवति इति। तृतीयप्रश्नः कथं तान् त्रीन् गुणान् अतीत्य वर्तते, कथं तान् गुणान् अतीत्य गन्तुं शक्नोति इति। अतीत्य वर्तते इत्युक्ते अतीत्य गन्तुं शक्नोति, गन्तुं पारयति इति। अत्र प्रथमश्लोकस्य प्रथमप्रश्नस्य समाधानं दत्तं। कैर्लिङ्गैः गुणान् एतान् अतीत्य इत्यत्र 22तमश्लोके 22तमश्लोके प्रकाशञ्च प्रवृत्तिञ्च न द्वेष्टि सम्प्रवृत्तानि इत्येवं तस्य लक्षणं किम् इति तत्र उक्तम्। अनन्तरश्लोके किम् आचारः, तस्य आचारः इत्युक्ते लोकव्यवहारः कथं भविष्यति इति त्रयोविंशतितमश्लोके उक्तवान्। उदासीनवदासीनः यत्किञ्चित् भवति चेदपि सः गुणानां कारणादेव अनेके विषयाः सम्भवन्ति खलु। गुणानां कारणादेव अस्माकं रागः द्वेषः इत्यादीनि भवन्ति। यदा जनैः सह सम्पर्कः भवति तैः सह कथम् अस्माकं व्यवहारः भवति इति तत् अस्माकं गुणान् अनुसृत्य एव भवति। अत्र गुणातीतः सर्वैः सह समबुद्ध्या वर्तते। सर्वैः सह सर्वेषु व्यवहारेषु समबुद्ध्या एव वर्तते। अयं गुणातीतः इत्युक्ते ब्रह्मनिष्ठः। अत्र अहम् इति देह देहे आत्मभावना न भवति। देहे आत्मभावना अपगता अस्ति। अत एव सः सर्वान् समदृष्ट्या पश्यति इति अत्र विषयः। उदासीनवत् उत् आसीनः अर्थात् न कस्यचित् पक्षं भजति इति शङ्कराचार्याणां भाष्यमासीत्। एवमेव अनन्तरश्लोके अपि एवम्। अनन्तरश्लोकद्वये अर्थात् 24तमश्लोके 25तमश्लोके च गुणातीतस्य आचारः अर्थात् तस्य लोकव्यवहारः कथं भवति इत्येव श्रीकृष्णः वदति। इदानीम् अस्माभिः 24तमश्लोकः इदानीम् अस्माभिः द्रष्टव्यः। श्रीनिवास कृपया पठतु। समदुःखसुखस्वस्थः। अथैवाचार्य समदुःखः सुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः। समदुःखसुखः इत्येव अलम्। समदुःखसुखः इति तत्र दुःखः शब्दस्य अनन्तरं विसर्ग आवश्यकता नास्ति। समदुःखसुखः इति पूर्वमपि अयं शब्दः वयं दृष्टवन्तः। पूर्वमपि इत्युक्ते द्वितीयाध्याये अयं शब्दः इमं शब्दं वयं दृष्टवन्तः।
समदुःखसुखः इति समदुःखसुखः इति न समदुःखः इति न समदुःखसुखः इति अत्र पदविभागं पश्यामः समदुःखसुखः स्वस्थ समदुःखसुखः इति एक एव शब्दः अनन्तरं स्वस्थः अनन्तरं समलोष्टाश्मकाञ्चनः इति एक एव शब्दः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियः इति अन्यः शब्दः तुल्यप्रिया प्रियो धीरः इति वर्तते खलु तत्र तुल्यप्रिया प्रियः अनन्तरशब्दः धीरः अनन्तरं च तुल्यनिन्दात्मसंस्तुतिः इति चतुर्थपादं सर्वमपि एक एव शब्दः तुल्यनिन्दात्मसंस्तुतिः इति इदानीम् अर्थं पश्यामः समदुःखसुखः स्वस्थः समदुःखसुखः इत्युक्ते किम् अयं शब्दः पूर्वमपि अस्माभिः दृष्टः आसीत् समे दुःखसुखे यस्य सः इति दुःखसुखः इति दुःखे दुःख सुखे इति खलु समे दुःखसुखे द्वितीय द्विवचनं खलु अतः समम् इति शब्दः समे इति खलु फलं फले इतिवत् समं समे दुःखसुखे यस्य सः समदुःखसुखः इति अर्थात् सुखं शब्दस्य अर्थः कः यत् इन्द्रियस्य सुखकरं भवति खम् इति शब्दस्य अर्थः इन्द्रियमिति खम् इति शब्दस्य सुखं सुखम् इत्युक्ते यत् इन्द्रियस्य आनुकूल्य किं तत्र अस्माकं प्रारब्धकर्मवशात् सुखानि दुःखानि च भवन्ति खलु इन्द्रियाणां मनसश्च यत् अनुकूलं भवति तत् सुखमिति इन्द्रियाणां मनः अपि वर्तते इन्द्रियाणि सुखानि सुखानि न अनुभवन्ति मनः एव तत्र इन्द्रियैः वस्तूनि प्राप्यन्ते बाह्यवस्तूनि अथवा बाह्यविषयाः इन्द्रियैः प्राप्यन्ते परन्तु सुखं दुःखं च कुत्र वर्तते इत्युक्ते मनसि एव वर्तते अत एव मनसश्च इन्द्रियाणां मनसश्च अनुकूलस्थितिः एव सुखमिति इन्द्रियाणां मनसश्च प्रतिकूलस्थितिः दुःखमिति अनुकूल इन्द्रियाणां मनसश्च अनुकूलस्थितिः सुखं प्रतिकूलस्थितिः दुःखम् इति अस्माभिः ज्ञातव्यम् यदा अनुकूलस्थितिः भवति उत्तमं तत्र कार्यालये किञ्चित् एसि इत्यादि वर्तते अथवा कुत्रचित् गत्वा गृहे एसि इत्यादिकं वर्तते एवमेव सर्वाणि सुखसाधनानि भवन्ति इति चेत् सः सुखी भवति सुखसाधनानि न भवति किञ्चित् कालपर्यन्तं यदि एलेक्ट्रिसिटी अपगच्छति चेत् अत्यन्तम् उद्विग्नो भवति अत्यन्तं किं न केवलम् उद्विग्नः अपि तु क्रुद्धः अपि भवति एलेक्ट्रिसिटी डिपार्ट्मेण्ट् अधिकृत्य क्रुद्धः अपि भवति एवं न भवति अयं गुणातीतः सः समदुःखसुख यद्यपि सुख इन्द्रियाणां सुखञ्च इन्द्रियाणां मनसश्च सुखं वा वर्तते दुःखं वा वर्तते सः समः भवति कस्मात् कारणात् इत्युक्ते तत्र पूर्वमपि अस्माभिः दृष्टं साधनादशायां मुमुक्षुः किं करोति अत्र शङ्करानन्द व्याख्यायाम् एकः विशिष्टः विषयः तत्र उक्तः अस्ति किं साधनदशायां मुमुक्षुः किं करोति साधनदशायां तत्रापि समदुःखसुखः एव भवति परन्तु अत्र अहं तितिक्षा तत्र तितिक्षा इति शब्दः वर्तते खलु तितिक्षा तितिक्षा इत्युक्ते धैर्येण सहनं धैर्येण सुखस्य वा दुःखस्य वा सहनं तितिक्षा इति तत्र अहं बुद्धिः वर्तते मुमुक्षोः अहं बुद्धिः वर्तते एव इदं सुखानि दुःखानि च आगच्छन्ति अपगच्छन्ति आगमापायिनो अनित्याः इति श्रीकृष्णेन अपि उक्तं खलु आगमापायिनो अनित्याः तान् तितिक्षस्व भारत इति उक्तवान् एवं तितिक्षा तत्र भवति परन्तु अत्र तितिक्षा कारणात् न परन्तु आत्मज्ञानावशात् इति तितिक्षावशात् समदुःखसुखः इति साधनदशायां लोवर् स्टेटस् इदानीं समदुःखसुखः कस्मात् कारणात् इत्युक्ते तत्र देहे आत्मबुद्धिः एव नास्ति अहं देहेन्द्रियसङ्घातः नास्मि इति अत्र आत्मबुद्धिः एव नास्ति इति कारणात् सः सर्वाण्यपि दृश्यानि इव पश्यति इति अहम् असङ्गः शुद्ध निर्गुणः इत्येवं सः जानाति इत्येवं समदुःखसुखः कस्मात् कारणात् इत्युक्ते सुख सः स्वस्थः अनन्तरशब्दः स्वस्थः इति वर्तते समदुःखसुखः स्वस्थः इति समदुःखसुखः कस्मात् कारणात् इत्युक्ते न तु तितिक्षावशात् अपि तु स्वस्थः स्वस्थत्वात्
अर्थात् स्वस्थः इति शब्दस्य अर्थः कः? स्वस्मिन् स्तः, गृहस्थः इत्युक्ते गृहे स्थितः। एवं प्रकोष्ठस्थः एवं अथवा शयनागारस्थः इति तत्र तत्र वसति इति। एवं स्वस्थः इत्युक्ते स्वस्मिन् एव वर्तते। स्वस्मिन् इत्युक्ते स्वरूपे एव वर्तते। तदा द्रष्टुः स्वरूपे अवस्थानम् इति पतञ्जलेः सूत्रं वर्तते खलु। तदा योगः चित्तवृत्तिनिरोधः तदा द्रष्टुः स्वरूपे अवस्थानमिति। स्वरूपे अवस्थानं नाम किम्? अहं निर्गुणः असङ्गः इति ज्ञानमेव स्वरूप अवस्थानम्। अत्रापि अत्र अहम् इत्युक्ते अहं देहात्मवान् इति देहे देहेन्द्रियसङ्घाते आत्मभावः न भवति तस्य। परन्तु अहं शुद्धचैतन्यमेव, शुद्धचैतन्यस्वरूप एव अहम् आत्मा इति तत्र भावनायां तिष्ठति, परिनिष्ठितः अस्ति। अत एव सः सुखं वा दुःखं वा न गणयति। एवं भवति। समदुःखसुखः कस्मात् कारणात् इत्युक्ते स्वस्थः इति। स्वस्थः इति कारणात् समदुःखसुखः भवति। स्वस्थः इति कारणादेव समलोष्टाश्मकाञ्चन। अनन्तरवाक्ये अनन्तरपादे द्वितीयपादे किमस्ति? समलोष्टाश्मकाञ्चनः इत्युक्ते तत्र शङ्कराचार्यवर्णां भाष्यं वयं पश्यामः चेत् आचार्याः सर्वेषां शब्दानां विग्रहवाक्यानि अपि ददति आचार्याः। सर्वेषां शब्दानाम् अर्थात् समदुःखसुखः इत्यत्रापि विग्रहवाक्यं ददति। एवमेव समलोष्टाश्मकाञ्चनः इत्यत्रापि सर्वत्र अथवा प्रायः सर्वत्र शङ्कराचार्याणां भाष्ये वयं विग्रहवाक्यमपि द्रष्टुं शक्नुमः। कथं शब्दस्य अर्थः अवगन्तव्यः इति। समलोष्टाश्मकाञ्चनः लोष्टं च लोष्टम् इत्युक्ते मृत्पिण्डः इति। लोष्टमर्दी तृणच्छेदी इति कश्चित् सुभाषितं वर्तते खलु। एवं लोष्टम् इत्युक्ते मृत्पिण्डः। मृत्पिण्डं तत्र पुरतः वर्तते। अथवा अश्म इत्युक्ते स्टोन् इति वदामः खलु। स्टोन् अश्म। अश्मैव तिष्ठ अश्मैव भव इति उपनयनसमये वटुम् उद्दिश्य वदामः। अश्मैव भव, स्थिरो भव इति। अर्थात् धैर्येण आत्मानं निर्वह इति। इत्येवं तत्र मन्त्राः वर्तन्ते। एवं अश्म इत्युक्ते स्टोन्। काञ्चन वयं जानीमः। काञ्चनम् इत्युक्ते गोल्ड् इति, सुवर्णं। तत्र सुवर्णं वर्तते, अश्म वर्तते, लोष्टं वर्तते, लोष्टः वर्तते। वयं तु सामान्यतः काञ्चनमेव स्वीकुर्मः। परन्तु अत्र ज्ञानी कथं वर्तते इत्युक्ते समलोष्टाश्मकाञ्चनः। यः कश्चित् धनं ददाति चेदपि सः सुखं न प्राप्नोति, किमपि न प्राप्नोति। धनं प्रायः केनचित् कारणेन स्वीकरोति वा न वा न जाने। उदाहरणतया कश्चित् उत्तमः ज्ञानी स्वामी वर्तते इति चिन्तयति। तस्य समीपं गत्वा यदि भवान् किञ्चित् धनं ददाति चेत् अपि सः अत्यन्तं सन्तुष्टो न भवति। न ददाति चेदपि भवान् न ददाति चेदपि सः किं तत्र तस्य मनसि अपेक्षा एव नास्ति खलु। अयं मम समीपम् आगतः धनं ददाति चेत् अहं सन्तुष्टो भविष्यामि इति अपेक्षा एव न भवति तस्य मनसि। अत एव सः भवान् धनं ददाति वा न ददाति वा सः उभयत्रापि तुल्यः इत्युक्ते उभयत्रापि तस्य मनसि न कश्चित् विकारः जायते। सन्तोषः इति विकारः न जायते, किम् असन्तुष्टिः इत्यपि विकारः न जायते इत्येवं। समलोष्टाश्मकाञ्चनः लोष्टं च अश्म च काञ्चनं च लोष्टाश्मकाञ्चनाः। समे लोष्टः अश्म च काञ्चनं च यस्य इत्युक्ते यस्य मनसि एवं तस्य भावना वर्तते। सः सर्वाणि अपि समरूपेण पश्यति इति। सर्वाण्यपि समरूपेण पश्यति। बाह्यविषयाः सर्वेपि किं दृश्यानि इव पश्यति एव। अंतःकरणविषयान् अपि दृश्यान् इव पश्यति। प्रथमवाक्ये प्रथमपादे समदुःखसुखः इति। दुःखं वा सुखं वा क्रोधः वा किम् अन्यानि विषयान् सन्ति खलु। धीः भीः इत्यादिकं सर्वं ते सर्वे अपि तानि सर्वाण्यपि अन्तःकरणवस्तूनि अथवा सर्वे अन्तःकरणविषयाः। अत्र द्वितीयपादे लोष्ट अश्म काञ्चन इति बाह्यविषयाः।
अन्तःकरणविषयेषु वा बाह्यविषयेषु वा सः तुल्यः इत्येव अर्थः। अनन्तरं च तुल्यप्रियाप्रियो धीरः। तुल्यप्रियाप्रियः अर्थात् किम्? प्रियं च अप्रियं च इति प्रियाप्रिये, प्रियं च अप्रियं च इति प्रियाप्रिये। सः तुल्यप्रियाप्रियः इत्युक्ते प्रिये वस्तुनि वा अप्रिये वस्तुनि वा सः तुल्यः वर्तते। तस्य प्रियं वस्तु कथं भवति इति अस्माकं मनसि प्रश्नः उदेति। तस्य मनसि इदं प्रियम् इदम् अप्रियम् इति न भवति, परन्तु लोकदृष्ट्या यत् प्रियं भवति, लोकदृष्ट्या काञ्चनम् अत्यन्तं प्रियं भवति। भवान् काञ्चनं ददाति चेदपि तत्र तुल्य एकस्मिन् तत्र विकारः न जायते। यत्किमपि अप्रियं करोति चेदपि, गुरोः समीपं गत्वा यत्किञ्चित् अप्रियं करोति चेदपि सः शनैः मम प्रारब्धमिति इति मत्वा परेच्छा प्रारब्धमिति तत्र अस्माकं पञ्चदश्यां वर्तते परीक्षा प्रारब्धमिति। ज्ञानी तस्य स्वेच्छा प्रारब्धं न भवति, मया एतत् करणीयमिति कर्तव्यता भावना न वर्तते। परन्तु कश्चित् गच्छति, तस्य पुरतः गच्छति, आत्मनः दुःखान् सर्वान् अपि तत्र ज्ञानिनः समीपं निवेदयति। यदि कश्चन स्वामी किञ्चित् आशीर्वादं करोति चेदपि मम दुःखानि अपगतानि भवन्ति इति तस्य मनसि वर्तते। स्वामी किञ्चित् शृणोति एव, किमपि समाधानं दत्वा तं प्रीत्या प्रेषयति एवं, परन्तु तस्य मनसि विकारः न जायते। एवं तुल्यप्रियाप्रियः ज्ञानिदृष्ट्या किमपि न प्रियं भवति, ज्ञानिदृष्ट्या किमपि अप्रियं न भवति, परन्तु परेषां दृष्ट्या अन्येषां दृष्ट्या प्रियं वस्तु भवति, अप्रियं वस्तु भवति। एवं तुल्यप्रियाप्रियः एवम् अर्थात् लोकवासना इति एकः शब्दः वर्तते। तत्र विवेकचूडामण्यां वयं दृष्टवन्तः लोकवासना इति। लोके जनाः किं चिन्तयन्ति, लोके जनानां कृते तस्य वस्तुनः वाल्यू वर्तते, परन्तु अत्र वाल्यू न भवति, सर्वेषामपि जीरो वाल्यू एव, सर्वेषां वस्तूनां जीरो वाल्यू एव भवति यदि कश्चित् उत्तमः ज्ञानी वर्तते चेत्। एवं तुल्यप्रियः एवं तत्र किं तुल्यप्रियः धीरः, तुल्यनिन्दास्तुतिः इति अनन्तरपादे वर्तते। तुल्यप्रियः धीरः। धीरः इत्युक्ते सामान्यार्थः कः? धीयं राति गृह्णाति निगृह्णाति इति, धियं बुद्धिं निगृह्णाति इति। तत्र साधनदशायामपि धीरः शब्दः वर्तते। साधनदशायामपि तत्र तितिक्षावशात् साधनदशायामपि तत्र मुमुक्षुः वर्तते, सः किं करोति? निन्दा वा स्तुतिः वा सः तितिक्षाभावनया सः स्वीकरोति। परन्तु अत्र साधनदशा अपगता, साधनदशायाः अतीतः अयं ज्ञानी। अत एव इयम् अवस्था ज्ञानी अवस्था अथवा सिद्धावस्थायां किम्? आत्मज्ञानवशात् देहेन्द्रियसङ्घाते तत्र अभिमानाभावः तेन कारणेन सः तुल्यनिन्दास्तुतिः अपि भवति, तुल्यप्रियः अपि भवति। तुल्यनिन्दास्तुतिः इत्यपि निन्दा च किम् आत्मसंस्तुतिः, तुल्यनिन्दात्मसंस्तुतिः, निन्दा च आत्मसंस्तुतिश्च निन्दात्मसंस्तुतिः इति। आत्मसंस्तुतिश्च तुल्य किं तत्र निन्दा च आत्मसंस्तुतिश्च निन्दात्मसंस्तुतिः इति। तत्र द्विवचनं खलु। एवं सः तुल्यः भवति द्वयोः अपि यदा यः कश्चित् आगत्य किमपि निन्दति अथवा किमपि मिथ्या अभियोगं करोति, अयं स्वामी किमपि न जानाति इति वा, अयं स्वामी किम् अनेकान् विषयान् तत्र वक्तुं शक्नुमः। इदानीम् अस्माकं स्वामिनः एव अस्माकं पञ्च बैग् इव वर्तन्ते। सर्वे जनाः तान् उद्दिश्य एव यत्किञ्चित् वदन्ति। all these god men, they are all bogus people इत्यादिकं सर्वे जनाः निन्दन्ति। परन्तु केषाञ्चित् विषये तत्र किमपि किञ्चित् तथ्यं वर्तते, परन्तु केषाञ्चित् विषये न भवति।
परन्तु सर्वान् स्वीकृत्य वयं एते सर्वे अपि किं तत्र वञ्चकाः इति वा परप्रतारकाः इति वा वयं चिन्तयामः चेत् अत्यन्तं खेदकरम् अथवा दुःखकरः विषयः। एवं तुल्यनिन्दात्मसंस्तुतिः, तुल्ये निन्दात्मसंस्तुति यस्य, तुल्ये निन्दात्मसंस्तुति यस्य सः तुल्यनिन्दात्मसंस्तुतिः इति। यद् यः निन्दति तं प्रति द्वेषः न भवति, यः स्तुतिं करोति, आत्मसंस्तुतिं करोति, आत्मसंस्तुतिः इत्युक्ते कश्चित् आगत्य स्वस्य स्तुतिं करोति इति न, ज्ञानिनः स्तुतिं करोति, स्तुतिं करोति चेदपि सः ज्ञानी सन्तुष्टिं न प्राप्नोति इति। यदि वयं शङ्कराचार्याणां भाष्यं पश्यामः चेत् तुल्यनिन्दात्मसंस्तुतिः, तुल्ये निन्दात्मसंस्तुतिः यस्य यतेः सा तुल्यनिन्दात्मसंस्तुतिः। तत्र मधुसूदनसरस्वत्याः व्याख्यायामपि दोषकीर्तनगुणकीर्तने यस्य तुल्ये दोषकीर्तनगुणकीर्तने यः कश्चिदागत्य दोषानां गणनं करोति, अन्यः कश्चिदागत्य गुणानां कीर्तनं करोति, तथा किमपि वा भवतु ज्ञानी तुल्यः भवति, तत्र द्वयोः मध्ये द्वयोः अपि तुल्यः भवति इति। अत्र तितिक्षावशात् न, तितिक्षावशात् साधनदशायां तितिक्षा भवति, परन्तु अत्र सिद्धदशायां ज्ञानवशात् ज्ञानवशात् सः तुल्यः भवति, सर्वेषु तुल्यः भवति। अनन्तरश्लोके अपि श्रीकृष्णः एवमेव वदति, अनन्तरश्लोके अपि किमाचारः इति प्रश्नस्यैव समाधानं। किमाचारः इति शब्दस्य इति प्रश्नस्य समाधानरूपेण अथवा उत्तररूपेण त्रयः श्लोकाः सन्ति। अर्थात् त्रयोविंशतितमश्लोकः, चतुर्विंशतितमश्लोकः, पञ्चविंशतितमश्लोकः इति श्लोकत्रयमपि किमाचारः इति प्रश्नस्य उत्तररूपेण सन्ति। अत्र अनन्तरश्लोकं पठतु श्रीनिवास। मानावमानयोस्तुल्यः। एवमाचार्य। मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते। पूर्वश्लोके अन्यः विषयः अपि द्रष्टव्यः अस्ति। तत्र उदासीनवद प्रथमश्लोके कथं तस्य कानि तस्य चिह्नानि, गुणातीतस्य चिह्नानि कानि इति तत्र द्वाविंशतितमश्लोके उक्तं खलु। द्वाविंशतितमश्लोके प्रकाशं च प्रवृत्तिं च न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति इति। तत्र किम् आत्मप्रकाशलक्षणानि इति शङ्कराचार्यैः तत्र उक्तमासीत्। एतत् सर्वमपि परप्रत्यक्षं न भवति। परप्रत्यक्षं न भवति इत्युक्ते अन्ये जनाः ज्ञातुं न शक्नुवन्ति। उदाहरणतया मम मनसि किं वर्तते इति भवान् न ज्ञातुं शक्नोति। एवमेव वयं ज्ञानिनः समीपं गच्छामः, अयं वस्तुतः ज्ञानी वा न वा इति कथं ज्ञातुं शक्नुमः? सः एव, तस्य मनसि एव या भावना, तस्य स्थितिं स एव जानाति, वयं न जानीमः। अर्थात् परप्रत्यक्षं न भवति। यत् तत्र द्वाविंशतितमश्लोके उक्तं तत् परप्रत्यक्षं न भवति, आत्मप्रत्यक्षं भवति। परन्तु श्लोकत्रये यदुक्तं तत् परप्रत्यक्षमपि भवति। गुणावर्त तत्र अन्यैरपि ज्ञायन्ते इति। तत्र त्रयोविंशतितमश्लोके उदासीनवदासीनः गुणैः यो न विचाल्यते इत्यत्र। अनन्तरश्लोके समदुःखसुखः स्वस्थः इत्यत्रापि सुखं वा भवतु दुःखं वा भवतु सः समः भवतु, लोष्टाश्मकाञ्चनेषु सर्वत्रापि सः समबुद्धिः वर्तते। सर्वाण्यपि परप्रत्यक्षाणि इत्युक्ते वयं द्रष्टुं शक्नुमः, ओ अयं महात्मा इति वयं द्रष्टुं शक्नुमः। एवम् अनन्तरश्लोके अपि, अर्थात् पञ्चविंशतितमश्लोके अपि परप्रत्यक्षाणि लिंगानि, अर्थात् परप्रत्यक्ष अथवा परप्रत्यक्षाणि चिह्नानि वयं द्रष्टुं शक्नुमः। अयं गुणातीतः, यत्किञ्चित् फलं ददातु वा तुष्टः भवति। तुष्टः इत्युक्ते तूष्णीं सः समबुद्ध्या वर्तते। किमपि अन्यत् अत्यन्तं मूल्यवत् वस्तु ददामः चेदपि तत्रापि सा किमपि तस्य मनसि विकारः न भवति। एवं वयं द्रष्टुं शक्नुमः। अत्र पञ्चविंशतितमश्लोके अपि मानावमानयोस्तुल्यः, अत्रापि
साधनदशायामपि स एव करोति। साधनदशायां मुमुक्षुः अपि मान अवमानयोस्तुल्यः इति। तत्र पूर्वश्लोकान् यदि वयं पश्यामः चेत् द्वितीयाध्याये तृतीयाध्याये तत्र तत्रस्थान् श्लोकान् वयं पश्यामः चेत् तत्रापि मुमुक्षुणा किं कृतं? मुमुक्षुणा तितिक्षा बुद्ध्या एतत् सर्वमपि अभ्यस्तमासीत्। एतत् सर्वमपि अभ्यासरूपेण तितिक्षा मया तितिक्षा करणीया इति बुद्ध्या। परन्तु तत्र अहम् अहं भावना इति वर्तते। अहं भावना इत्युक्ते अहङ्कारः न, अहम् अहम् इति बुद्धिः वर्तते। परन्तु अत्र अहम् इति बुद्धिः देहेन्द्रियादिषु न वर्तते इति कारणात् मानं वा भवतु अपमानं वा भवतु, मानशब्दस्य अर्थः कः? तत्र शङ्करानन्दव्याख्यायां लिखन्ति उपचारैः बहुकरणम् इति लिखन्ति। उत्तमः उत्तमः शब्दः। उपकारैः बहुकरणम्। उपकारः इत्युक्ते किम्? मानः उपचारैः बहुकरणम्। उपचारः इत्युक्ते किम्? वयम् अस्माकं देवतार्चनायां षोडशोपचारपूजा इति वदामः। षोडश उपचाराः भवन्ति तत्र। उपचारः इत्युक्ते कश्चित् अस्माकं गृहं प्रति आगच्छति, अहम् उत्थाय झटिति उत्थाय अहं तम् आह्वयामि। सः एकः उपचारः। यदि मम प्रकोष्ठे एव स्थित्वा सः आगच्छतु, तत्र तिष्ठतु, तत्र उपविशतु वा न वा अहं न जानामि, मम गृहम् आगतवान् इति अहं प्रकोष्ठे एव स्थितोऽस्मि चेत् सः उपकारः न भवति। यदि अहं प्रत्युद्गच्छ इति वा किमपि शब्दः वर्तते, प्रत्युत्थानं। प्रत्युत्थानम् इत्युक्ते सः आगच्छति, अहं प्रत्युत्थानम् इत्युक्ते झटिति उत्थाय तस्य स्वागतं करणीयम्। एवं सः उपचारः। अनन्तरम् आवाहनम्, आसनं, पाद्यम् इत्यादीनि उपचाराः इत्यादीनि उपचाराः इति कथ्यन्ते खलु। तत्र षोडशोपचाराणां विषये एकः श्लोकः अपि वर्तते। आवाहनासनं पाद्यम् अर्घ्यम् आचमनं तथा स्नान वस्त्र उपवीतानि किमपि वर्तते। स्नानं वस्त्र उपवीतानि गन्धपुष्पे च धूपकम् दीपं नैवेद्यताम्बूले प्रदक्षिणविसर्जने। दीपं नैवेद्यताम्बूले इति षोडशान् उपचारान् वयं तत्र देवतार्चनसमये वयं कुर्मः। सर्वाणि वस्तूनि तत्र सम्पन्नानि भवन्ति वा न वा इति वक्तुं न शक्नुमः, परन्तु वयं यत् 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 शक्यते तत् कुर्मः। तदेव अन्ते अपि स्तोत्रं न, अपराधक्षमापणश्लोकः अपि वर्तते। यत्किञ्चित् मया कृतं तत्र किमपि मन्त्रदोषो वा क्रियादोषो वा भवति चेत् कृपया तत् सम्पन्नम् इत्येव भवान् चिन्तयतु इति प्रार्थयित्वा वयं विरमामः। एवं भवति तत्र। तत्र उपचारः वयं कुत्रचित् गच्छामः इति चिन्तयन्तु, कस्याञ्चित् सभायां गच्छामः। सभायां गच्छामः चेत् ते अस्मान् आह्वयन्ति अत्र उपविशतु इति। यदि प्रथमपङ्क्तौ उपवेशयन्ति चेत् अस्माकं तुष्टिः भवति। अथवा स्टेज् उपरि तत्र आह्वयन्ति चेत् ततोपि हृष्टाः भवामः। यदि यः कश्चित् न परिगणयति, न कश्चित् पश्यति अथवा न कश्चित् आगच्छन्तु उपविशन्तु इत्यपि न वदति, भवान् एव गत्वा तत्र अन्तिमः पङ्क्तौ तत्र उपविशति चेत् तत्र किं तत्र उपचारः नास्ति, अथवा तत्र चेर्स् अपि न सन्ति इति वा, न कश्चित् भवन्तं न परिगणयति इति चिन्तयन्तु। एवं उपचारस्य किं तिरस्कारः, उपचारभावना तिरस्कारभावना द्वयोः विषयोः अपि सः तुल्यबुद्ध्या वर्तते। तत्र तितिक्षावशात् न, तितिक्षा इति न चिन्तनीयं, तितिक्षा साधनदशायामेव। अत्र ज्ञानवशात्, अत्र आत्म किं बुद्धिः देहेन्द्रियादिषु न वर्तते इति कारणात् इति। अनावमानयोः तुल्यः। तत्र शङ्करानन्दाः किं लिखन्ति इत्युक्ते उपचारैः बहुकरणं। बहुकरणम् इत्युक्ते टु मेक् सम्बडि बिग्, बहुकरणम्। अथवा अपचारैः लघूकरणम् अवमानम्, अपचारैः लघूकरणम्। तत्र किमपि आसनं न ददति ते के इत्युक्ते तत्र निर्वाहकाः। एवं लघूकरणम् इत्युक्ते मेकिङ्ग् हिम् फील् स्माल् इति। लघूकरणं च तयोः उभयोः तुल्यः इति। तुल्यः स्वप्रारब्धविषयात्, तयोः विषयभूते देहे आत्मत्वभावना अभावात् इति ते लिखन्ति। देहे आत्मत्वभावना अभावात् इति कारणात्
सः किं करोति? सः किं मानं वा भवतु अपमानं वा भवतु, एवमेव साधनदशायां कथं सहति इत्युक्ते साधनदशायां तितिक्षाबुद्ध्या सहति। अन्यः श्लोकः अपि वर्तते। किम् अवमानात् तपोलाभः सम्मानात् तु तपः क्षयः इति बुद्ध्या वयं सर्वे सामान्याः जनाः। तत्र अवमानात् तपोलाभः इत्युक्ते अत्र अस्माकं किं सम्मानं न भवति इति चिन्तयन्तु। प्रायः मम एव केचित् गुण तत्र उत्तमगुणाः न सन्ति मयि एव, अत एव मां न सम्मानितवन्तः इति किञ्चित् मम मनसि चिन्तनं भवति। अपमानात् तपोलाभः, तपः इत्युक्ते किञ्चित् आलोचनं, मया एव एवं न भवितव्यम् इति वा। यदि मयि उत्तमगुणाः सन्ति, तत्र ते सम्मानं कुर्वन्ति, तदा किं भवति? ओ, अहम् उत्तमः इति मम मनसि अहङ्कारः प्रविशति इति तत्र तपोक्षयः, सम्मानात् तु तपः क्षयः इति तत्र वर्तते। तपोक्षयः न तपः क्षयः, सम्मानात् तु तपः क्षयः, अवमानात् तपोलाभः इति साधनदशायां। परन्तु अत्र आत्मत्वभावना अभावात्, आत्मत्वभावना एव नास्ति, देहे आत्मत्वभावना एव नास्ति इति कारणात् मानापमानयोः तुल्यः। अनेनैव कारणेन अनेनैव कारणेन तुल्यः मित्रारिपक्षयोः। कस्य कस्य न कश्चित् मित्रं भवति, न कश्चित् शत्रुः भवति। अरि इत्युक्ते शत्रुः। न कश्चित् मित्रं भवति, न कश्चित् शत्रुः भवति। अतः द्वयोर्मध्ये तुल्यः एव भवति। तत्र सर्वेषु भूतेषु मैत्रः करुण एव च इत्यपि वयं दृष्टवन्तः। कुत्र? मित्र अरिपक्षयोः मैत्रः, सर्वेषु भूतेषु मैत्रः इति कुत्र दृष्टवन्तः? द्वादशाध्याये त्रयोदशश्लोके वयं दृष्टवन्तः। तुल्यो मित्रारिपक्षयोः इति। यथा गुणातीतः व्यवहरति तथैव उत्तमभक्तः अपि अनन्यभक्ति इति तत्र दृष्टमासीत् अस्माभिः। तत्र उत्तमभक्तः अपि एवमेव व्यवहरति, स्थितप्रज्ञः अपि एवमेव व्यवहरति। स्थितप्रज्ञः, ज्ञानी, गुणातीतः, एवमेव उत्तमभक्तः, सर्वे समानशब्दाः एव, समानार्थकशब्दाः एव। यः स्थितप्रज्ञः स एव गुणातीतः, स एव उत्तमः भक्तः, स एव अत्र गुणातीतः अपि। चतुर्दश अध्याये एवं तुल्यः मित्रारिपक्षयोः स्वयं तस्य स्वयं मित्राणि न भवन्ति। केचन जनाः मित्रत्वबुद्ध्या आगच्छन्ति, केचन जनाः शत्रुत्वबुद्ध्या आगच्छन्ति। एवं तस्य मनसि, ज्ञानिनः मनसि इदं मित्रम्, अयं शत्रुः इति मित्रभावना वा शत्रुभावना वा न भवति तत्र ज्ञानिनः मनसि। परन्तु अन्ये जनाः मित्रभावेन आगच्छन्ति, केचन जनाः शत्रुभावेन आगच्छन्ति, परन्तु तत्र द्वयोः अपि तुल्यबुद्ध्या एव वर्तते इति। तुल्यः मित्रारिपक्षयोः। एवं सर्वारम्भपरित्यागी, आरम्भाः इत्युक्ते तत्रापि शङ्कराचार्यैः तत्र अर्थः दत्तः। आरभ्यन्ते इति आरम्भाः इति, आरभ्यन्ते इति आरम्भाः अर्थात् किमपि मया करणीयम्, एतत् किमपि मया प्राप्तव्यम् इति वा, अथवा अहम् उत्तमानि कर्माणि करोमि इति वा। कश्चित् स्वामी वर्तते इति चिन्तयन्तु, कश्चित् आचार्यः वा, कश्चित् अन्यः कश्चित् वा स्वामी अथवा गुरुः इति चिन्तयन्तु। केचन किं चिन्तयन्ति, मया तत्र किम् आश्रमस्य निर्माणं करणीयं, तत्र आश्रमस्य किं सज्जीकरणं सम्यक् भवतु इति वा केषाञ्चित् जनानां मनसि वर्तते। केचन गुरवः, केचन गुरवः इत्युक्ते पापुलर् गुरवः सन्ति, VIP गुरवः केचित् सन्ति। तेषां कृते किं कश्चित् आगच्छति चेत् सः किं कियत् धनं ददाति इति प्रायः तेषां मनसि वर्तते इति मम बुद्धिः। परं कस्मात् कारणात् इत्युक्ते बृहत् एस्टाब्लिश्मेण्ट् वर्तते, तत्र बृहत् एस्टाब्लिश्मेण्ट् वर्तते, महता किं गम्भीररूपेण तत्र सर्वेषां विषयाणां सज्जीकरणं तत्र अपेक्षितम्। अतः तत्र तस्य मनसि वर्तते। परन्तु अत्र वयं किं तु पश्यामः इत्युक्ते उत्तमज्ञानी,
सम्यक् ज्ञानी विषये एव अत्र विषयः, न तु गुरूणां विषये। पापुलर् गुरवः भवन्ति, सेलिब्रिटी गुरूस् भवन्ति। सेलिब्रिटी गुरूस् इदानीन्तनकाले सेलिब्रिटी गुरूस् गुरून् वयं पश्यामः चेत् तत्र किमपि रैंप वाक् इव रैंप अपि वर्तते। रैंप उपरि तत्र गत्वा अस्मिन् पक्षे अपि जनाः भवन्ति, दक्षिणपक्षे अपि जनाः सन्ति। तान् सर्वान् अपि तत्र किं कृत्वा आशीभिः पूरयित्वा तत्र गुरवः गच्छन्ति। ते सर्वेपि अत्यन्तं उत्साहेन किं तत्र किं कीर्तनम् इत्यादिकं न, अत्यन्त उत्साहेन कुर्दनं कुर्दनं कुर्वन्ति। दे विल् बि जम्पिङ्ग्। सो एवं वयं पश्यामः। परन्तु अत्र तादृशानां स्वामिनां प्रस्तावः नास्ति। अत्र तूष्णीं ज्ञानिनां प्रस्तावः एव। तुल्यः मित्रारिपक्षयोः सर्व आरम्भपरित्यागी मया आश्रमस्य निर्माणं करणीयम् इति तस्य मनसि भावना न वर्तते। उत्तम अनन्तरं च सात्विककर्माणि भवन्ति। सात्विककर्माणि इत्युक्ते अध्यापनादिकं वा इत्यादिकं करणीयमिति। तत्रापि यद्यपि अध्यापनादिकं करोति, प्रायः सत्त्वगुणकर्माणि करोति। उदाहरणतया केचन आचार्याः अनेके सन्ति। ते अध्यापनं कुर्वन्ति, शास्त्राणाम् अध्यापनं कुर्वन्ति। अरे अयम् आरम्भपरित्यागी नास्ति इति न चिन्तनीयम्। तस्य मनसि अहं करोमि इति अहं भावना न भवति। अहं करोमि इति भावना न भवति। कश्चित् आगत्य पृच्छति, अथवा केचन छात्राः आगच्छन्ति, तान् अध्यापयति। एवं तत्र दोषः नास्ति। सर्वारम्भपरित्यागी इत्यत्र यत्र कर्माणि एव मास्तु इति न, कर्माणि भवन्ति, परन्तु तत्र आत्मबुद्धि अहं करोमि इति अहं बुद्धिः न भवति। एवम् अस्माभिः मन्तव्यं, ज्ञातव्यं। सर्वारम्भपरित्यागी गुणातीतः स उच्यते। सः गुणातीतः इति वयं द्रष्टुं शक्नुमः। एते गुणाः अपि एतानि चिह्नानि अथवा एतानि लिङ्गानि अपि परप्रत्यक्षाणि लिङ्गानि, अर्थात् वयं सर्वे द्रष्टुं शक्नुमः। मानावमानयोः अयं तुल्यः, एवमेव मित्रारिपक्षयोः अपि अयं तुल्यः। सर्वारम्भपरित्यागी इति तत्र मया किमपि बृहत् किं इन्स्टिट्यूशन् स्थापनीयम् इत्यादि न भवति। परन्तु करोति चेदपि यदि आत्मभावना न भवति चेत् सः ज्ञानी एव। बृहत् स्थापना सर्वदा कुत्रचित् काटेज् मध्ये स्थातव्यमिति न। यः कश्चित् करोति चेदपि सः उत्तमः ज्ञानी चेत् तस्य मनसि आत्मभावना न भवति इति अस्माभिः ज्ञातव्यमस्ति। गुणातीतः स उच्यते। इदानीम् अत्र विरमामः। अत्र श्लोकद्वयम् अत्र अवशिष्टम्। श्लोकद्वयस्य अध्ययनम् अग्रिमकक्षायां कृत्वा अनन्तरकक्षायां वयम् अध्यायस्य किम् उपसंहारम् अथवा अध्यायस्य सिंहावलोकनं करिष्यामः। अत्र कश्चित् प्रश्नः वर्तते वा श्रीनिवास? धन्यवादः आचार्य। प्रश्नाः न सन्ति आचार्य। तत्र सर्वारम्भपरित्यागी इत्यत्र शङ्करानन्दव्याख्यायाम् एकं वाक्यं वर्तते। अयं ब्रह्मभावापन्नः आप्तसकलकामत्वात् इति ते लिखन्ति। आप्तसर्वकामत्वात् ब्रह्मभावापन्नः, ब्रह्मभावापन्नतया आप्तसकलकामत्वात् इत्युक्ते ज्ञानी इत्युक्ते कथं भवति? आप्तकामः भवति, तस्य मनसि कामनाः न भवन्ति। सर्वे विषयानन्दाः तस्य ब्रह्मानन्दस्य लेशाः एव इति तत्र शङ्करानन्दव्याख्यायां ते उट्टङ्कयन्ति। एतस्यैवानन्दस्य अन्यानि भूतानि मात्राम् उपजीवन्ति इति एकं वाक्यं वर्तते, उपनिषद्वाक्यं। ब्रह्मानन्दस्य एव अंशाः, अत्यन्तं लघु अंशाः एव अन्यानि आनन्दानि इति। विषयानन्दः वर्तते, आनन्दानि इति न, आनन्दाः। विषयानन्दः वर्तते, यत्किञ्चित् विषयं प्राप्य अहम् आनन्दम् अनुभवामि। विषयानन्दाः सर्वेपि ब्रह्मानन्दस्य लवलेशाः इव इति अत्र शङ्करानन्दव्याख्यायां तत्र वर्तते। ब्रह्मानन्द इत्युक्ते ब्रह्मशब्दः अस्य अर्थः कः? अनन्तं, पूर्णमिति। यः पूर्णावस्थायां वर्तते तस्य अपेक्षा किं वर्तते? यः पूर्णावस्थायां वर्तते तस्य मनसि कामनाः एव न भवन्ति इति, आप्तकामः इति।
आत्मकामः आप्तकामः इति। यः आत्मानं प्राप्तवान् सः आप्तकामः इति। अत्र विरमामः। हरिः ओम् तत्सत्।